ओम मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। गतपाठे अस्माभिः यद्यत् पठितं तत् स्मरामः। बहुव्रीहिसमासप्रकरणे वयं स्मः। गतपाठे तावत् अङ्गुलेर्दारुणी इति सूत्रं पठितं। तस्य उदाहरणं प्रत्युदाहरणं च दृष्टं। ततः द्वित्रिभ्यां शमूर्ध्नः इति श इति समासान्तप्रत्ययविधायकं सूत्रं पठितं। तत्रैव वार्तिकं पठितम्। अपप्रत्ययविधायकं नेतुर्नक्षत्रे अवक्तव्यः इति। ततः अन्तर्बहिर्भ्यां च लोम्नः इति सूत्रं पठितम्। अप इति प्रत्ययविधायकमेव अन्तर्लोमः बहिर्लोमः इति तस्य उदाहरणद्वयं दृष्टम्। ततः सूत्रं प्रचलति अस्माकम्। अङ्नासिकायाः संज्ञायां न सञ्चासूरात् इति। अस्य सूत्रस्य अर्थः अस्य च उदाहरणे वयं स्मः। द्रुणसः इति उदाहरणं साधनीयं वर्तते। तत्र द्रुणस इत्यवस्थायां तत्र द्रुरिव नासिका यस्य इत्यस्मिन् अर्थे तत्र लौकिकविग्रहम् अलौकिकविग्रहं च कृत्वा नासिका शब्दस्य स्थाने नस् इति आदेशं च विधाय ततः तत्र आदौ समासान्तप्रत्ययः अच् इति, ततः नासिका शब्दस्य नस् इति आदेशं च विधाय द्रुनस् इति अवस्थायां स्मः। ततः अस्माभिः णत्वविधायकं सूत्रम् अपि आरब्धं वर्तते। णत्वविधायकस्य सूत्रस्य पूर्वपदात् संज्ञायामगः इत्यस्य केवलं पदच्छेदमेव वयं गतपाठे विचारितवन्तः। इदानीं तत्सूत्रमादाय अग्रे अस्माभिः विचारः कर्तव्यः वर्तते। पूर्वपदात् संज्ञायामगः इति सूत्रे पदद्वयम् अस्ति। पूर्वपदात् पदत्रयम् अस्ति। पूर्वपदात् संज्ञायां किञ्च अगः इति। तत्र पूर्वं चैतत् पदञ्च पूर्वपदं तस्मात् पूर्वपदात् इति। संज्ञायां सप्तम्यन्तम् अगः अविद्यमानः गः यस्मिन्, नाम अविद्यमानः गः यस्मिन् सः अग् तस्मात् अगः इदं पदं पूर्वपदस्य विशेषणं भवति इत्युक्तम्। नाम पूर्वपदात्, कीदृशात् पूर्वपदात्? यत् पूर्वपदम् अग् वर्तते। अग् अर्थात् अविद्यमानः गकारः गवर्णः यस्मिन्, तादृशं पूर्वपदं भवेत्। तस्मात् परस्य किमपि भविष्यति। यत् किं भविष्यति इति तु तत्र अनुवृत्य अस्माभिः सूत्रार्थः पूर्तिं प्रति नेतव्यः। अत्र सूत्रे कथयति पश्यन्तु व्याख्याता। पूर्वपदात् नाम रसाभ्याम् इति सूत्रमस्ति खलु। रसाभ्यां नोणः समानपदे इत्यस्मात् रसाभ्यां नोणः इति अनुवर्तते। रसाभ्याम् इत्यनुवृत्तम् इति उक्तवान् ग्रन्थकारः। कथयति पूर्वपदशब्देन पूर्वपदस्थं लक्ष्यते। पूर्वपदशब्देन पूर्वपदस्थं, पूर्वपदे तिष्ठति यत् निमित्तं रेफषकारादिः सः प्रकृते निमित्तम् अत्र लक्ष्यते। कथयति रसाभ्याम् इत्यनेन लब्धो रेफः षश्च प्रत्येकम् अन्वेति इति। रसाभ्याम् इत्यनेन लब्धः यः रेफः अपि च यः शः शवर्णः सः प्रत्येकम् अन्वेति। नाम तत्र प्रत्येकं नाम प्रत्येकं यत् पूर्वपदं वर्तते तत्र तस्य अन्वयः भवति इति। अपि च
अट्कुप्वाङ्नुं व्यवायेऽपि इत्यस्यापि अत्र अनुवर्तनम् अस्ति, तद् अग्रे वक्ष्यति। अनुवर्तनम् अस्ति इति बुद्धौ स्थापयन्तु सद्यः। किञ्च तत्र संहितायाम् इति कश्चन अधिकारः अपि वर्तते। तदाह किमाह नाम सूत्रार्थम् आह। आह अर्थात् कथयति। किं कथयति पश्यन्तु। पूर्वपदस्थात् निमित्तात् नस्य णः स्यात् संज्ञायां गम्यमानायां। गम्यमानायां तु अहं भवतां बोधनाय कथयन्नस्ति। नाम संज्ञा गम्यमाना यदा भवति तदा नकारस्य ण इति वर्णः भवति, परन्तु नकारस्य णत्वविधानाय अस्माभिः तत्र निमित्तत्रयं ज्ञायते। निमित्तद्वयं तु अस्माभिः शब्दाधिकारप्रकरणे साक्षात् पठितमेव। तृतीयं निमित्तमपि अस्माभिः श्रुतं पठितपूर्वं च वर्तते। प्रथमं निमित्तं ऋ इति, द्वितीयं निमित्तं ष इति, तृतीयं च निमित्तं ऋ इति वर्णः भवति। अतः किं कथयति, पूर्वपदस्थान् निमित्तात् एतेषु किञ्चन एकं निमित्तं समस्तपदे न्यूनातिन्यूनं पदद्वयं भवत्येव, अन्यथा समासः न शक्यते। अतः तत्र समस्तपदे पूर्वपदं यद् वर्तते तस्मिन् पूर्वपदे तन्निमित्तं तेषु त्रिषु निमित्तेषु यत्किमपि एकं निमित्तं स्यात्। तदा किं भवति, पूर्वपदस्थात् निमित्तात् नस्य णः स्यात्। तर्हि तस्मात् निमित्तात् पूर्वपदस्थात् उत्तरपदं यद् वर्तते, नाम द्वितीयं पदं यद् वर्तते, अन्तिमं यत् पदं वर्तते, तत्र यदि नकारः वर्तते तस्य नकारस्य ण इति आदेशः भवति इत्यर्थः। परन्तु अयं विधिः तदा एव, अयं णत्वविधिः तदा एव यदि णकारविधानात् काचित् संज्ञा जायमाना स्यात्। कस्यचित् व्यक्तिविशेषस्य तत्र नामावगमनं जायमानं स्यात्, अभिधेयत्वं गम्यमानं स्यात्, अथवा कस्यचित् आख्या स्यात्। एवं खलु। अग्रे किं कथयति, तत्र व्याख्यातारं पश्यन्तु। अगः इति पञ्चमी सूत्रार्थस्य कश्चन भागः अस्माभिः दृष्टः, अवशिष्टः भागः अपि पूरयिष्यते। तत्र इतोपि काचित् अपेक्षा वर्तते। कथयति अगः इति पञ्चम्यन्तं, तदस्माभिः पठितमेव। तस्य विग्रहोऽपि पठितः। अयं किं कथयति, गकार भिन्नात् परस्य इत्यर्थः, गकारात् परस्य नेति यावत् इति। तदाह न तु गकार व्यवधाने इति मूले उक्तं, न तु गकार व्यवधाने। नाम तत्र पूर्वपदस्थात् निमित्तात् अपि च उत्तरपदे यद्वर्तते नैमित्तिकम् अर्थात् नकारः, तत्र तस्य नाम निमित्तं तु भवति पूर्वपदे नाम पूर्वपदस्थं, न वर्णः भवति उत्तरपदे। तत्र तस्य नवर्णस्य णवर्णः तदा एव सम्भवेत् यदि पूर्वपदं यद्वर्तते तस्मिन् पूर्वपदे तस्मात् निमित्तात् परे गकारेण व्यवधानं न कृतं स्यात्। गकार व्यवधानं यदि अस्ति तर्हि णत्वं न भविष्यति। तद् उदाहरणेषु स्पष्टी भविष्यति विषयः। अतः किं कथितवान्, गकार भिन्नात् परस्य इत्यर्थः। तत्तु उक्तम्, अगः इत्यस्य अर्थः उक्तः। गकारात् परस्य न इति यावत्, एवं खलु। निमित्तात् परे यदि गकारः अस्ति मध्ये, तस्मात् उत्तरपदे विद्यमानस्य न वर्णस्य णवर्णः न भवति इति। यद्यपि गकार व्यवधाने सति अपि णत्वं भवति इति अस्माभिः पूर्वं पठितम् अस्ति। तत्केन
अट्कुप्वाङ्नुं व्यवायेऽपि इति। परन्तु प्रकृते अट्कुप्वाङ्नुम् इत्यादिषु पठितः गकारः यः वर्तते सः प्रतिषिध्यते, तस्य निषेधः उच्यमानः वर्तते। नाम गवर्णस्य व्यवधाने सति इदं सर्वं नाम इदानीं नत्वं न भविष्यति इति। तदाह न तु गकार व्यवधाने इति अग्रे कथयति। एतेन अट्कुप्वाङ्नुं व्यवायेऽपि इत्यनुवृत्तिः सूचिता। नाम अट्कुप्वाङ्नुं व्यवायेऽपि इत्यपि प्रकृते अनुवर्तते इति। केन? अगः इत्यनेन। अतः गवर्णं वर्जयित्वा अन्ये ये अट्कुप्वाङ्नुं व्यवायेऽपि इत्यत्र तत्र येषां वर्णानां व्यवधाने सत्यपि णत्वं भवितुम् अर्हन्ति ते वर्णाः तु परिगणयिष्यन्ते। तैः वर्णैः व्यवधाने सति तु नकारस्य णत्वं भविष्यति, प्रकृते अपि भविष्यति। परन्तु तेषु एकः गवर्णः यः वर्तते तस्य गवर्णस्य एव अत्र निषेधः क्रियते। नाम पूर्वपदस्थात् रेफात् परः अथवा षकारात् परः अथवा ऋवर्णात् परः यदि ग वर्णः वर्तते पूर्वस्मिन् पदे एव, तर्हि तस्मात् उत्तरपदे तस्मात् अन्यत्र अनन्तरं विद्यमाने पदे न वर्णस्य णकारः न भविष्यति। सः ग इति वर्णः नास्ति। यदि अट्कुप्वाङ्नुम् इत्यादिषु यः कोऽपि वर्णः तत्र निमित्तवर्णात् परे यदि अस्ति पूर्वपदे, तदा तु नकारस्य णकारः भविष्यति, क्लेशः नास्ति। अन्तानि वयम् उदाहरणानि इदानीं द्रक्ष्यामः। तर्हि उदाहरणे तु वयं स्मः एव, उदाहरणम् अस्माकं प्रचलत्येव। अग्रे किं कथयति चेत् कथयति अट्कुप्वाङ्नुं व्यवायेऽपि इत्यस्य अनुवृत्तिः सूचिता। अग्रे कथयति अन्यथा अगः इत्यस्य वैयर्थ्यं स्यात् इति। अन्यथा अगः इति वचनस्य अपेक्षा एव का? वैयर्थ्यं खलु स्यात्। यदि प्रकृते अट्कुप्वाङ्नुं व्यवायेऽपि इत्यस्य अनुवर्तनं न स्वीक्रियेत अथवा गकार व्यवधाने सत्यपि तत्र णत्वं यदि स्यात्, तर्हि तादृशणत्वे सति अगः इति प्रतिषेधस्य किं प्रयोजनम्? अतः अगः इति प्रतिषेधेन इदमपि ज्ञायते अट्कुप्वाङ्नुं व्यवायेऽपि इत्यस्य अत्र अनुवर्तनं भवति। अनुवर्तने सति तत्र एकस्य वर्णस्य निषेधः क्रियते इति तावदेव। कथयति खण्डपदत्वात् अप्राप्तौ वचनमिदम्। एवं खलु तत्र रसाभ्यां नोणः समानपदे इति अणत्वम् अपि च अट्कुप्वाङ्नुं व्यवायेऽपि इति च णत्वम् अखण्डपदविषयं वर्तते। अखण्डपद विषये नाम अखण्डपदम् इति कस्य अर्थः तत्र क्रियते? समानपदे। नाम एकस्मिन्नेव पदे यदि रेफषकाराभ्यां परे न वर्णः भवति तर्हि तस्य णत्वं भवति। एवं किल? एकस्मिन्नेव पदे प्रकृते निमित्तनैमित्तिकयोः मध्ये यदि अट्कुप्वाङ्नुम् इत्येतैः व्यवधानं कृतं भवति तदापि णत्वं भवति इति उच्यते। ताभ्यां सूत्राभ्यां ये द्वे सूत्रे अस्माभिः तत्र रसाभ्यां णोनः इति शब्दाधिकारप्रकरणे पठितमासीत्, भवन्तः स्मरेयुः। किञ्च अट्कुप्वाङ्नुं व्यवायेऽपि इति अस्माभिः तत्र इदमपि सूत्रं शब्दाधिकारप्रकरणे एव पठितम् अस्ति। रामेण, रामाणाम् इत्यादि रूपाणां साधनसमये। अस्तु। आम्, तर्हि तत्र उभाभ्यां सूत्राभ्याम् एकस्मिन् एव अखण्डपदे तत्र णत्वं क्रियते। प्रकृते द्रुनस् इति तु अखण्डपदं नास्ति, एतत्तु समस्तपदम् अस्ति। अखण्डपदं नाम एकमेव पदम्, असमस्तं च पदम्। प्रकृते द्रु इति एकं पदम्, अपरं च पदं नासिका यस्य स्थाने नस् इति आदेशः कृतः वर्तते, समासान्तः अच् इति च प्रत्ययः कृतः वर्तते। अतः प्रकृते तु अखण्डपदत्वं नास्ति।
प्रकृते तु खण्डपदत्वं वर्तते। खण्डपदत्वं नाम समस्तपदत्वं। समासः प्रकृते वर्तते, पदद्वयम् अत्र वर्तते। पदद्वये तु तत्र रसाभ्यां नोणः समानपद इत्यनेन सूत्रेण अट्कुवाङ्नुं व्यवायेपि इत्यनेन वा सूत्रेण णत्वं नोक्तं णत्वं भवितुं नार्हति। अतः प्रकृते पूर्वपदात् संज्ञायामगः इति तत्र णत्वप्रकरणे अष्टमाध्यायस्य चतुर्थे पादे णत्वप्रकरणस्य इदं सूत्रं पठ्यते, णत्वविधानस्य इदं सूत्रं पठ्यते इति। एवञ्च तत्र सूत्रस्य अपेक्षा अस्माभिः ज्ञाता। अतः इदानीम् उदाहरणं यदस्माभिः चिन्त्यमानम् अस्ति तत्र संगतिः कर्तव्या। कथयति द्रुरिवेति वृक्ष इवेत्यर्थः। तत्सर्वम् अस्माभिः पूर्वं कृतं। द्रोणस् इति निर्मीयते। द्रुनस् एतावत् पर्यन्तम् अस्माभिः, द्रुनसा एतावत् पर्यन्तम् अस्माभिः व्युत्पत्तिः चिन्तिता वर्तते। तत्र न इति वर्णः, तत्र पूर्वपदं वर्तते द्रु, उत्तरपदं वर्तते नस इति। अपि च प्राक्पदं पूर्वपदं यद् वर्तते तत्र तत्पदस्थन्निमित्तं वर्तते रेफः, दकारोत्तरवर्ती रेफः। अतः उत्तरपदे यस्य स्थाने णत्वं कर्तव्यं सः अपि वर्तते न इति। पूर्वपदं च अग् अपि वर्तते, तस्मिन् गकारः नास्ति, रेफात् परः गवर्णः नास्ति, अतः णत्वं भवति, द्रुणस इति लभ्यते। तदेव अत्र बहुव्रीहेः अच् तद्बहुव्रीहि समासः भवति, अतः अच् इति भवति इति सर्वम् अस्माभिः पठितम्। अग्रे च नासिका शब्दस्य नसादेशः इत्यपि अस्माभिः कृतं। णत्वं प्रकृतसूत्रेण णत्वं भवति, द्रुणसः इति प्रयोगः सिद्ध्यति। द्रुरिव नासिका यस्य इति विग्रहस्य अस्माभिः कृतः आसीत् इति स्मरेयुः भवन्तः। अस्तु, अग्रिमः प्रयोगः तत्र वर्तते खरणसः। द्रोणसः कस्यचित् संज्ञा अस्ति, कस्यचित् नाम अस्ति, अतः एव णत्वम् इत्यपि स्मर्तव्यम्। यदि कस्यचित् नाम न स्यात् तर्हि णत्वं न भविष्यति, तदपि अग्रे वक्ष्यते। अग्रे कथयति मूले उदाहरणं किं, खरणसः। तत्र खर इव नासिका यस्य एवमुच्यते खलु, अथवा खरस्य इव नासिका, खरस्य नासिका इव नासिका यस्य इत्यपि विग्रहः कर्तुं शक्यते। परन्तु प्राक्तन उदाहरणे कथं विग्रहः कृतः, द्रुरिव नासिका यस्य द्रुणसः इति। तत्र यदि किमित्युच्यते चेत् खर इव नासिका, खर नासिका, खरस्य नासिका इव नासिका यस्य यदि, तर्हि तु तत्र अस्माभिः एकं वार्तिकं पठितम् आसीत्। तेन वार्तिकेन प्रकृते समासः वक्तव्यः। भवन्तः वार्तिकं स्मरेयुः इति अहं चिन्तयामि। बहुव्रीहि प्रकरणस्य आरम्भे एव तत्र पठितमासीत् अस्माभिः सप्तम्युपमान पूर्वपदस्योत्तरपदलोपश्च इति पठितमासीत्। अतः प्रकृते तदेव यथा तत्र उदाहरणं दृष्टम् अस्माभिः, उष्ट्रमुखम् इव मुखं यस्य सः उष्ट्रमुखम्, तर्हि प्रकृतेपि खरनासिकेव नासिका यस्य सः खरणसः इति तत्र विग्रहः प्रदर्शनीयः। तत्र किं तदेव तेन वार्तिकेन सप्तम्युपमानपूर्वपदस्योत्तरपदलोपश्च इत्यनेन वार्तिकेन तत्र खरनासिका इत्यत्र नासिका इत्यस्य लोपः भवति, अपि च खर इति अवशिष्यते।
तस्य नासिका इत्यनेन समासः भवति खरनासिका इति भवति। अतः प्रकृते बहुव्रीहि समासः तेनैव वक्तव्यः, तेन वार्तिकेन। अतः प्रकृते ऐन्नासिकायाः संज्ञायां न सञ्चास्थूलात् इत्यनेन समासान्तः अच् इति प्रत्ययः नासिका शब्दस्य तत्र नस् इति आदेशः। अतः खर नस् खर नस इति तत्र सिद्ध्यति। ततः तत्र णत्व विधानम् णत्वं भवति पूर्वपदात् संज्ञायाम् अगः इत्यनेन णत्वे सति खरणसः इति प्रयोगः लभ्यते एवं खलु। अतः अस्य सिद्धिः एवं रीत्या कर्तव्या। ततः कथयति प्रत्युदाहरणम् इदानीं प्रस्तौति। किम् अगः किम् नाम सूत्रे णत्वविधायके सूत्रे अगः इति कुतः उक्तम्? यदि पूर्वपदात् संज्ञायाम् एतावदेव यदि उच्येत तर्हि किं स्यात्? तर्हि किं स्यात्? सः तु विषयः स्पष्टः एव अस्ति। नाम पूर्वपदे यत्र गकारेण व्यवधानं कृतं वर्तते, गकारेण व्यवधानं यत्र दृश्यते तत्र तादृशात् पूर्वपदस्थात् निमित्तात् अपि परस्य न वर्णस्य णत्वं भविष्यति। तत्तु नापेक्षितम्। अस्तु, तर्हि किं तादृशं स्थलम् इति चेत् कथयति ऋगयनम् इति। पश्यन्तु, तस्य विग्रहं कथयति ऋचाम् अयनम् ऋगयनम् इति। किं कथयति व्याख्याता? ऋवर्णान्नसृणत्वं वाच्यम् इति एकं वार्तिकम्। तेन वार्तिकेन उच्यते, नाम ऋवर्णादपि परस्य न वर्णस्य णकारः वक्तव्यः इत्यर्थः। इति वार्तिकस्यापि अत्र अनुवृत्त्या, नाम तस्यापि अत्र अनुवर्तनं भवति। क्व? पूर्वपदात् संज्ञायाम् अगः यथा रसाभ्यां नोणः इत्यस्य अनुवर्तनं भवति, तद्वद् तस्य ऋवर्णान्नसृणत्वम् इत्यस्यापि अनुवर्तनं भवति इति वार्तिकस्यापि अत्र अनुवृत्त्या णत्वं प्राप्तम् गकारेण व्यवधानान्न भवति इति भावः इति। अतः परन्तु पूर्वपदं यद् वर्तते अत्र ऋग् इति, तत्र गकारः लभ्यते। अतः गकारेण ऋवर्णात् परे गकार व्यवधानद्वारा प्रकृते उत्तरपदं यद् वर्तते अयनं तस्य नकारस्य ण इति न भवति। अन्यथा ऋगयनम् इति न स्यात्, ऋगयणम् इति स्यात्। अत्र णत्वस्य विधानं स्यात्। तत्तु णत्वं प्रकृते नापेक्षितम्। अतः अगः इत्युक्तम्। एवं खलु। तत्र उच्यते यद्यपि ऋगयनम् इत्यत्र गतसूत्रस्य किमपि तत्र प्रवर्तनं नास्ति। गतसूत्रं नाम अचविधायकं यत् समासान्तप्रत्ययम् अस्माभिः पठितम्। ऐनासिकायाः संज्ञायान् सञ्चास्थूलात् तस्य प्रसङ्गः नास्ति अत्र, परन्तु पूर्वपदात् संज्ञायामगः इत्यस्य प्रसङ्गः वर्तते। तस्य अतः प्रत्युदाहरणत्वेन इदं स्वीकृतम्। अग्रे किं कथयति? ऋवर्णात् इत्यस्य वार्तिकस्यापि अत्र अनुवृत्त्या णत्वं प्राप्तं गकारेण व्यवधानान्न भवति इति भावः। आम्, एषा पङ्क्तिः पठिता। अग्रे कथयति अत्र ऋचाम् अयनम् इति विग्रह प्रदर्शनं चिन्त्यं कथयति। नाम मूले दीक्षितेन यः विग्रहः दर्शितः सः विग्रहः न युज्यते। कुतः? नाम ऋचाम् अयनम् इति षष्ठ्यन्ततया यः विग्रहः प्रदर्शितः सः न युज्यते इति। कुतः? कथयति वाक्येन संज्ञानवगमात्। वाक्येन संज्ञा नावगम्यते। अतः तत्र नित्यसमासः एव वस्तुतः वक्तव्यः। अतः वाक्यं प्रदर्शयितुं न शक्नुमः। संज्ञा तु प्रकृते समासेन एव अवगम्यमाना वर्तते। अपि च समासे एव च तत्र णत्वविधानस्य प्राप्तिः, तस्याः प्राप्तेः च निषेधः प्रकृते उच्यमानः वर्तते। कस्यचित् नाम्नि समासः स्यान्नाम, परन्तु समस्तपदानां निवेशः स्यान्नाम, परन्तु यदि तेषां वयं समस्तपदानां विग्रहं कुर्मः, वाक्यं प्रदर्शयामः विग्रहं कृत्वा, तदा तत्र संज्ञा एव नावगम्यते। अतः संज्ञा एव नावगम्यते, तर्हि तस्य विग्रहोऽपि कथम्?
न सम्भवेत् खलु इति आक्षिप्यमाणं वर्तते। भवतु अग्रे कथयति। तर्हि एतावान् विषयः अत्र वर्तते। अत्र पश्यन्तु, वस्तुतः पूर्वपदे मूलशब्दः भवति ऋच् इति। ऋच् तत्र कुत्वविधानद्वारा गकारः लभ्यते, ऋग् इति, ऋचाम् ऋगयनम् इति। अतः पूर्वपदस्य तत्र कुत्वानन्तरं गकारः लभ्यते, अतः तस्य गकारसहितत्वं सम्प्राप्तं भवति। गकारसहितत्वे तु तत्र णत्वं न भवति, अतः ऋगयनम् इत्यत्रापि णत्वं न भवति। एवं खलु? कुतः? निषेधात्। अस्तु, अतः ऋगयनम् इत्यादिषु अपि णत्वं यथा न स्यात् तदर्थं तत्र अगः इति प्रतिषेधः उक्तः इत्यर्थः। अग्रे किमपि कथयति, मूले कथयति किम्? अस्तु, प्रत्याख्यानविचारः कथयिष्यते। तत् प्रत्याख्यानविचारः व्याख्यात्रा न कृतः। अस्तु, व्याख्यात्रा न कृतः, तर्हि वयं पश्यामः तत्र मूले किमुक्तं पश्यन्तु। अण्ऋगयनादिभ्यः इति अस्ति। इति निपातनात् अण्त्वाभावमाश्रित्य अगः इति प्रत्याख्यातं भाष्ये इत्यस्ति। कः अभिप्रायः चेत्, नाम सूत्रकारेण प्रयोगः कृतः। कः? अण्ऋगयनादिभ्यः। तत्र पश्यन्तु, प्रयोगः कृतः ऋगयन। अतः किं कथयति अग्रे? इति निपातनात् अण्त्वाभावम् आश्रित्य। इति निपातनात् णत्वाभावम् आश्रित्य। तत्र सन्धिः, वाक्ये सन्धिः कथं ज्ञातव्यः? विच्छिद्य वदामि। इति निपातनात् णत्वाभावं, णत्वस्य अभावं णत्वाभावम् आश्रित्य। तत्र सन्धिवशात् तकारस्य स्थाने ण इति वर्णः जातः वर्तते। यरोनुनासिकेनुनासिको वा। अतः इति निपातना णत्वाभावम् आश्रित्य, नाम णत्वस्य अभावम् आश्रित्य। नाम ऋगयनम् इति प्रयोगे गकारव्यवधाने सति नकारस्य णत्वं न स्यात् इति एतदर्थं ऋगयनम् इति काचित् संज्ञा वर्तते। इति एतदर्थं पूर्वपदात् संज्ञायामगः इत्यत्र अगः इति न वक्तव्यम् इति भाष्यकारेण उक्तं वर्तते। नाम ऋगयनम् इति प्रयोगार्थं गकारव्यवधाने सति अयनम् इत्यस्य नकारस्य णत्वं न स्यात्, तदर्थं तत्र अगः इति पदं पठनीयम् इति अपेक्षा एव नास्ति। कुतः? सूत्रकारेण स्वयमेव प्रयोगः कृतः वर्तते। किम्? अण्ऋगयनादिभ्यः, नाम ऋगयनादिभ्यः इति सूत्रकारेणैव प्रयोगः कृतः अस्ति। सूत्रकारेण एव ऋगयन इति शब्दः पठितः वर्तते, निपातितः वर्तते। अतः तत्र निपातनसामर्थ्यादेव प्राप्यमाणस्य नकारस्य णत्वविधानस्य निवृत्तिः कर्तुं शक्यते खलु? किमर्थं तत्र अगः इति प्रयोगः इति पदं पठनीयं? कुत्र? पूर्वपदात् संज्ञायामगः इति इत्यत्र। अतः अगः इति पदग्रहणं भाष्ये प्रत्याख्यातं वर्तते। तर्हि भवतां मनसि एतादृशी शङ्का स्यात्, किं तर्हि ऋगयनम् इति एकस्य पदस्य एकस्मिन्नेव पदे णत्ववारणाय अगः इति पदचारितार्थ्यं वर्तते वा? अन्यत्र क्वापि तस्य चारितार्थ्यं नास्ति वा? इति चेत् भाष्यकारेण प्रत्याख्यानं कृतमित्येत् तेन ज्ञायते यत् अन्यत्र चारितार्थ्यम् अगः इत्यस्य नास्ति। अन्यत्र कदाचित् संज्ञात्वम् एव न लभ्यमानं वर्तते। अतः तत्र णत्वप्राप्तिरपि न जायते। यदि अन्ये तादृशाः प्रयोगाः स्युः, मम बुद्धौ सद्यः न सन्ति, यदि स्फुर्येरन् तर्हि परस्परं
तत् चिन्तयितुमपि शक्यते, परन्तु भाष्यकारस्य प्रत्याख्यानेन तु ज्ञायते ऋगयनम् इति एकस्य एव प्रयोगस्य साधनाय सूत्रकारेण तत्र अगः इति ग्रहणं कृतं वर्तते। सद्यः तु अत्र इदमेव ज्ञायमानं वर्तते। तर्हि अन्यानि यानि पदानि सन्ति तत्र संज्ञायाः अभावादेव तत्र णत्वं न प्राप्नोति इति कश्चन विषयः अत्र अवगन्तुं शक्यते। अस्तु, अयं कश्चन विचारः। व्याख्यात्र इदानीं कश्चन विचारः उच्यमानः वर्तते। प्रकृते पूर्वपदासंज्ञायामगः इत्यस्य उदाहरणस्य इतोपि अधिकस्पष्टतायै, अपि च पूर्वपदासंज्ञायामगः इत्यस्य अन्यानि अपि उदाहरणानि भवितुमर्हन्ति, यथा वार्ध्रीणसः, शूर्पणखा, शूर्प इव नखाः यस्याः सा शूर्पणखा इत्यपि उदाहरणं प्रसिद्धं श्रूयते एव। अतः तदपि उदाहरणम् अस्माभिः प्रकृते स्वीकर्तुं शक्यते। कुतः? संज्ञा गम्यते, णत्वानन्तरं संज्ञा गम्यते, संज्ञा गम्यते इति कृत्वा तत्र णत्वं भवति, न वर्णस्य स्थाने ण इति वर्णः भवति इत्यर्थः। अस्तु, अग्रे कथयति कश्चन विचारः, नाम अस्य सूत्रस्य इतोपि अधिक सूक्ष्मतया स्पष्टतार्थं। किं कथयति चेत् रघुनाथ इत्यादौ संज्ञायां णत्वं शङ्क्यम्, न च इत्यनेन आरब्धवान्, न च रघुनाथ इत्यादौ संज्ञायां णत्वं शङ्क्यम् प्रयोगः वर्तते। रघुनाथ कस्यचित् संज्ञा अपि वर्तते, रघूनान्नाथः रघुनाथः, रघुवंशीयानान्नाथः रघुनाथः। तत्र अथवा रघुनाथः येषां रघुनाथः इत्यपि भवितुमर्हति, कथञ्चित् विग्रहः भवितुमर्हति, यः कोऽपि समासः आश्रयितुं शक्यते। अस्माकं तु णत्वम् आदाय विचारः वर्तते। कथयति प्रकृते अपि, नाम एतादृशप्रयोगेष्वपि तत्र णत्वं न शङ्क्यम्, एवं किल? कुतः णत्वं न शङ्क्यम् तत् कथयति। न, णत्वस्य प्राप्तिः अत्र अस्ति वा न वा इति आदौ द्रष्टव्यं। वस्तुतः संज्ञायाम् इति एकं विषयं विहाय अन्यथा प्राप्तिः वर्तते। कथं पश्यन्तु, पूर्वपदं वर्तते रघु, उत्तरपदं वर्तते नाथ। रघु इति पूर्वपदे निमित्तं वर्तते रेफः, अपि च तत्पदम् अग् अपि अस्ति, नाम तस्मिन् पदे गकारः नास्ति, गकारेण व्यवधानं नास्ति। अतः एतत् सर्वं दृष्ट्वा, अपि च रघुनाथः इति कस्यचित् संज्ञा वर्तते, अतः एतत् सर्वं दृष्ट्वा अत्र णत्वं भवितुम् अर्हति, णत्वं कर्तव्यं, रघुनाथः इति प्रयोक्तव्यं, परन्तु तथा न प्रयुज्यते, रघुनाथः इत्येव प्रयोगः उच्यते। तर्हि प्रकृते तत्र णत्वं कुतः न इति चेत् प्रकृते णत्वमेव न भवति, परन्तु णत्वस्य शङ्का जायते। तर्हि णत्वं कुतः न कर्तव्यम् इति चेत् कथयति णत्वेन चेत् संज्ञा गम्यते इत्यर्थात्। नाम पूर्वपदासंज्ञायामगः इत्यनेन तदा एव णत्वं कर्तुं शक्यते यदि णत्वविधानेन काचित् संज्ञा जायमाना वर्तते। यदि णत्वेन संज्ञानाशः जायमानः वर्तते, संज्ञानाशः नाम यस्य यथा संज्ञा श्रूयमाणा वर्तते सा संज्ञा न लभ्यमाना वर्तते यदि, तर्हि तु णत्वं न कर्तव्यम्, संज्ञायां गम्यमानायाम् एव णत्वं कर्तव्यम्। संज्ञा तु वर्तते रघुनाथः, न तु रघुनाथः। रघुनाथः इति णत्वयुक्ता संज्ञा कस्यापि नास्ति एतत् अस्मिन् शब्दे। आम्, यदि लोके केनचित् स्वस्य पुत्रस्य अथवा स्वस्य जनस्य नाम एव णत्वयुक्तं व्यवह्रियमाणं वर्तते रघुनाथः, तदा तु णत्वं कर्तुं शक्नुमः धैर्येण, यथा शूर्पणखः, शूर्पणखा। परन्तु लोके क्वापि, न च वाङ्मये क्वापि रघुनाथः इति प्रयोगः न श्रूयते, कस्यापि संज्ञा एवं रीत्या न श्रूयते, वर्तमानेऽपि न श्रूयते, न च पूर्वमासीत्, भविष्ये अपि तथा सम्भवः नास्ति। यतः रघुनाथः इति प्रसिद्धं नाम त्यक्त्वा अप्रसिद्धं रघुनाथः इति को वा स्वस्य पुत्रस्य संज्ञां करिष्यति।
अतः प्रकृति ऋणत्वे सति संज्ञा न गम्यमाना वर्तते। ऋणत्वं तदा एव कर्तव्यं यदि संज्ञा गम्यमाना वर्तते, शूर्पणखः द्रुणसः खरणसः इत्यादिषु। अतः प्रकृते रघुनाथ इत्यत्र ऋणत्वे कृते सति संज्ञायाः अपायः भवति, संज्ञात्वं न तिष्ठति कृत्वा ऋणत्वम् अपि न भवति। अतः रघुनाथः इत्येव प्रयोगः तत्र भवति इत्यर्थः। कथयति ऋणत्वेन चेत् संज्ञा गम्यते इत्यर्थात्। तदेव रघुनाथ इति शब्दविषये एव अग्रे कथयन्नस्ति। किम् इह तु कृतेणत्वे संज्ञात्वभङ्गापत्तेर्नणत्वम्। तदेव णत्वं यदि कुर्मः तर्हि संज्ञाभङ्गापत्तिः स्यात्, संज्ञायाः एव नाशः स्यात्। संज्ञा च का वर्तते, रघुनाथः इति संज्ञा वर्तते। अतः प्रकृते ऋणत्वं न शङ्क्यम् इति अग्रे कथयति। तत्र भाष्यस्य युक्तिम् अपि प्रदर्शयति। अतएव भ्रियो संज्ञायाम् इति सूत्रभाष्ये किं कथयति, भ्रियो संज्ञायाम् इति सूत्रे भाष्ये अस्तु भ्रियो संज्ञायाम् इति सूत्रे भाष्ये य एते संज्ञायाम् विधीयन्ते तेषु नैवं विज्ञायते संज्ञायाम् अभिधेयायाम् इति तत्र उक्तम्। इति सूत्रे भाष्ये य एते संज्ञायाम् विधीयन्ते, एते नाम के, ये केपि कार्यविशेषाः, णत्वादयः कार्यविशेषाः ये संज्ञायाम् गम्यमानायाम् विधीयन्ते तेषु विधीयमानेषु नैवं विज्ञायते, नाम एवं न विज्ञायते। किं संज्ञायाम् अभिधेयायाम् इति नाम संज्ञा गम्यमाना यदा भवति तदा एतेषां तत्र प्रवृत्तिः कर्तव्या, एवं न विज्ञायते। किं तर्हि किं विज्ञायते, कथयति प्रत्ययान्तेन चेत् संज्ञा गम्यते इत्युक्तम्। नाम तादृश प्रत्यय विधानेन यदि संज्ञा गम्यमाना भवति, तत्र भ्रियो संज्ञायाम् इत्यत्र भृत्याः इत्यादिषु तत्र प्रयोगेषु इदं चिन्तनं कृतं वर्तते। तत्र प्रत्ययविचारः प्रकृत अस्माकं विचाराय उपलक्षणभूतः वर्तते। नाम तत्रत्यं भाष्यविचारमादाय अत्र तुलनां कुर्वन्नस्ति एषः व्याख्याता। नाम तत्र भ्रियो संज्ञायाम् इत्यादिभिः प्रत्ययाः तदैव भ्रियो असंज्ञायाम्, तत्र उक्तं भ्रियः असंज्ञायाम् इति, नाम असंज्ञायाम् गम्यमानायामेव तत्र प्रत्ययः विधातव्यः। संज्ञा यदि गम्यमाना वर्तते तर्हि तु तत्र क्यवादयः प्रत्ययाः न भवन्ति। तद्वत् प्रकृते अपि णत्वं तदा एव विधातव्यं यदि णत्वानन्तरं संज्ञा गम्यमाना वर्तते। यदि तत्र णत्वविधानेन संज्ञायाः भङ्गापत्तिः स्यात् तदा णत्वं न कर्तव्यम् इति। एवमेव तत्र विपरीतम् अस्ति, परन्तु निदर्शनं स्वीकृतवान् अस्ति। भ्रियः असंज्ञायाम्, नाम भ्रियः असंज्ञायां गम्यमानायामेव प्रत्ययाः कर्तव्याः। यदि प्रत्ययः कर्तव्यः, यदि प्रत्ययविधानेन संज्ञा गम्यमाना वर्तते तर्हि प्रत्ययः न कर्तव्यः इति कञ्चन तत्रत्यं प्रसङ्गम् आदाय प्रकृतं विचारं, रघुनाथ इति शब्दस्थं विचारं पोषयन्नस्ति व्याख्याग्रन्थकारः इत्युक्तं। नाम एवं तत्र उक्तं वर्तते इत्यर्थः। अग्रे किं कथयति, खुरेति। एतावान् विचारः तर्हि स्पष्टः स्यात् इति अहं चिन्तयामि। अत्रापि ऐनासिकायाः इत्यस्य एकं प्रत्युदाहरणम् अवशिष्टं, तद् मूले चर्चे प्रतिपादयन्नस्ति। एवं खलु, किं स्थूलनासिकः इति तत्र उच्यते। अस्थूलात् इति किं नाम तत्र उक्तं खलु, कश्चन प्रतिषेधोऽपि उक्तः वर्तते खलु। कुत्र, ऐनासिकायाः इति सूत्रे कः प्रतिषेधः, अस्थूलात् इति। नाम स्थूलशब्दात् परे यदा नासिका शब्दः भवति तस्य शब्दस्य नस् इति आदेशोऽपि न भवति, अपि च तादृश नासिकान्तात् अच् इति प्रत्ययोऽपि न भवति इत्यर्थः।
न अच् इति प्रत्ययः अच् इति प्रत्ययस्य एव निषेधो वा अयम् अथवा नसादेशस्य निषेधः तत्र प्रकृते यतः सत्यम् उभयोः अपि निषेधः यदि क्रियते तदापि स्थूलनासिकः इति प्रयोगस्तु लभ्यते एव। स्थूला नासिका यस्य सः स्थूलनासिकः इति तर्हि प्रकृते अपि गोस्त्रियोरुपसर्जनस्य स्त्रीप्रत्ययान्तत्वात् तेन ह्रस्वः भविष्यति। अपदिशा इत्यत्र ह्रस्वविधानेन अपदिशम् इति यथा अस्माभिः तत्र अव्ययीभावप्रकरणे कृतमासीत्, समासभेदः अस्ति, तत्र अव्ययीभावः आसीत्। प्रकृते तु तत् बहुव्रीहिसमासो वर्तते। किञ्च तत्पुरुषप्रकरणे अपि अस्माभिः असकृतगोस्त्रियोरुपसर्जनस्य इत्यनेन तत्र गोशब्दस्य स्त्रीप्रत्ययान्तस्य च उपसर्जनभूतस्य तत्र ह्रस्वः कृतः वर्तते। अतः प्रकृते अपि गोस्त्रियोरुपसर्जनस्य इत्यनेन ह्रस्वविधानेन स्थूलनासिकः इति प्रयोगः लभ्यते। सूत्रेण तु अस्थूलात् इति निषेधसामर्थ्यात् तत्र प्रकृते नसादेशोऽपि न विधीयते, न च समासान्तः अच् प्रत्ययः अत्र भवति। अपेक्षा एव नास्ति उभयोः। कुतः? यतः प्रयोगः अपेक्षितः अस्ति, सः वर्तते स्थूलनासिकः, न तु स्थूलनासिका इति प्रयोगः अपेक्षितः, न तु स्थूलनसः इति प्रयोगः अपेक्षितः। स्थूलनासिकः इत्येव प्रयोगः अपेक्षितः। अतः स्थूलशब्दात् तत्र उभयोः अपि विध्योः निषेधः उक्तः। अस्तु, इदं प्रत्युदाहरणं तावत् व्याख्यात्रा न चर्चितं, तत्र अविशेषत्वात्। इदानीम् अस्माभिः अग्रे वार्तिक नये प्रविश्यते। वार्तिकं वर्तते किं? खुरखराभ्यां वा नस् इति। खुरखराभ्यां, खुरश्च खरश्च खुरखरौ ताभ्यां खुरखराभ्याम् इति पंचमी विभक्तेः तत्र द्विवचनं भवति। वा इति विकल्पः। वा इति विकल्पः प्रकृतग्रन्थकारेणैव उपात्तः वर्तते। वस्तुतः भाष्ये विकल्पः न दृश्यते इति वक्ष्यते, अग्रे व्याख्यात्रा एव वक्ष्यते। नस् इति विधीयमानं प्रथमान्तं वर्तते, वा इति अव्ययं वर्तते। अतः वार्तिकस्य अर्थं पश्यामः। व्याख्यानं पश्यन्तु। खुरखराभ्यां परस्य नासिका शब्दस्य बहुव्रीहौ संज्ञायां गम्यमानायां नसादेशः वा वक्तव्यः इत्यर्थः इति वार्तिकस्य अर्थः। नाम विकल्पेन नसादेशः वक्तव्यः। एवं खलु? तर्हि कथयति, अग्रे कथयति, प्रकृतत्वादेव सिद्धे नसादेशवचनम् अच् प्रत्यय अनुवृत्ति निवृत्त्यर्थम्। एवं खलु? इदं कार्यं तु गतसूत्रेणापि सिद्ध्यति खलु? केन? ऐनासिकायाः संज्ञायां न सञ्चा स्थूलात् खलु? नस् इति तत्र नस् इति आदेशः एव कर्तव्यः नासिका शब्दस्य। तर्हि किमर्थं सूत्रेण एव न क्रियते? तर्हि तत्र प्रयोजनमुच्यते, वार्तिकस्य प्रयोजनमुच्यते। नाम प्रकृतत्वादेव सिद्धे, नाम सूत्रेणैव सिद्ध्यति स्म, परन्तु नसादेशवचनम् अच् प्रत्यय अनुवृत्तिनिवृत्त्यर्थम्। नाम तत्र ऐनासिकायाः संज्ञायां न सञ्चा स्थूलात् इत्यस्मात् अच् इति समासान्तप्रत्ययस्य अनुवर्तनं यथा न स्यात्, परन्तु नस विधानम् एव यथा स्यात्। नस इति आदेशविधानम् एव यथा स्यात् नासिका शब्दस्य स्थाने, तदर्थम् इदं वार्तिकम् आरब्धं वर्तते। अतः वार्तिकस्य प्रयोजनम् एवम् अवगन्तव्यम्। समीचीनम्। उदाहरणानि क्रमशः अवलोकयिष्यन्ते। खुरणाः, खरणाः,
इति तत्र उदाह्रियते। हा कथयति, किं कथयति? खुरौ इव नासिके यस्य इति विग्रहः। अलौकिक विग्रहः कः? खुर शब्दस्य च अर्थः ज्ञायेत इति अहं चिन्तयामि। गोः पादान्तभागविशेषः खुरः इत्युच्यते। तद् खुराकृतिः यस्य नासिकायाः सः खुरणाः इत्युच्यते। खुरणाः इति तद् प्रथमाविभक्तेः एकवचनं वर्तते। कथं वर्तते तद् सर्वां रूपसिद्धिं दृष्ट्वा भवन्तः तं विषयं स्पष्टीकरिष्यन्ति। खुरौ इव नासिके यस्य इति विग्रहः क्रियते। अलौकिकविग्रहः कथं? खुर औ नासिका औ अनेकमन्यपदार्थे इत्यनेन समासः प्रातिपदिकसंज्ञा सुब्लुक् खुर नासिका इति अवशिष्यते। तत्र खुरखराभ्यां वा नस् इत्यनेन वार्तिकेन नस् इति आदेशः क्रियते। अतः खुर नस् इति स्थितिः भवति। समासान्तः तु न भवति। वार्तिकारम्भसामर्थ्यात् एवं खलु। नाम समासान्तः अच् इति तु न भवति इत्यर्थः। अग्रे कथयति पूर्वपदात् संज्ञायाम् इति णत्वम्। पूर्वपदात् संज्ञायाम् अगः का स्थितिः लब्धा? खुरणस् इति आयातम्। खुरणस् इत्यवस्थायां सुप्रत्ययः। ततः कथयति अग्रे व्याख्याता अत्वसन्तस्य च धातोः इत्यनेन सूत्रेण तत्र खुरणस् इति असन्तं वर्तते, अस् अन्ते वर्तते इति कृत्वा तेन तत्र दीर्घः भवति, उपधः दीर्घः भवति। अतः खुरणस् इत्यत्र णकारोत्तरवर्तीयः अकारः तस्य दीर्घः जायते। खुरणास् खुरणास् इति भवति। खुरणास् सु खुरणासु इत्यवस्थायां हल्ङ्यादिना सोर्लोपः भवति। खुरणास् सस्य रुत्वे विसर्गे सति खुरणाः इति प्रथमाविभक्तेः एकवचने रूपं लभ्यते। द्विवचने खुरणसौ, बहुवचने खुरणसः, द्वितीया विभक्तिः खुरणसं, खुरणसौ, खुरणसः, खुरणसा, तृतीया चतुर्थी खुरणसे, पंचमी खुरणसः, षष्ठी खुरणसः, सप्तमी खुरणसि, बहुवचने खुरणस्सु। एवं रीत्या तत्र रूपाणि ज्ञातव्यानि। अस्तु, अग्रिमः प्रयोगः खरणाः इति। तत्र कथयति खररूपा नासिका यस्य इति विग्रहः। खररूपा अथवा तदेव खरस्य खरनासिका इव नासिका यस्य सः खरणाः इति। एवं खलु। तथा चेत् भोः मित्रमणे खरणाः इति यदि अत्र उदाह्रियते तर्हि तत्र एतेन विग्रहः आश्रितः कः? खररूपा नासिका इति विग्रहः उक्तः। ततः किं कथयन्नस्ति अग्रे? पक्षे खुरनासिक इति खरनासिक इति च भवति इत्यत आह। अस्तु, इति तु आह सम्यगाह, परन्तु मम बुद्धौ अधुना संशयः कः उत्पन्नः वर्तते। खरणाः इति खलु वक्तव्यम्, तर्हि तत्र खररूपा नासिका यस्य इत्युच्यते खलु। तर्हि तत्र रूपा इत्यस्य उत्तरपदलोपः केन वक्तव्यः? एवं किल। यदि उत्तरपदलोप विषयार्थं वयं तत्र गच्छामः, क्व सप्तम्युपमानोत्तरपदलोप वार्तिकं खलु पठितम् अस्माभिः। किम्? सप्तम्युपमानपूर्वपदस्योत्तरपदलोपश्च। तथा चेत् अत्र विग्रहः एवं रीत्या न सम्भवति, एवं रीत्या दर्शयितुं न शक्यते। तथा चेत् विग्रहः अत्र कः द्रष्टव्यः? तदेव खरनासिका इव नासिका यस्य सः खरणसः, खरणाः इति। तथा चेत्
पूर्वं यद् उदाहृतं ग्रन्थकारेण किं खरणसः इति तस्मिन् उदाहरणे प्रकृते च उदाहरणे किं वैचित्र्यम् इति शङ्क्यते अस्माभिः। प्रकृते यदि नाम प्रकृते यदि नाम तदेव खररूपानासिका इति यदि विगृह्यमाणं वर्तते तर्हि तु तत्र उत्तरपदलोपव्यवस्था केन समासश्च केन इत्यस्ति खलु विषयः। अतः अत्र किञ्चित् दृष्टिः अस्ति कर्तव्या। अस्तु, प्रकृते विग्रह वैचित्र्यं दर्शितं स्यात् नाम व्याख्यात्रा तत्र खररूपा नासिका इति विग्रहदर्शने रूपा इति उत्तरपदस्य विधानं तु चिन्तनीयम्। यदि उत्तरपदं प्रकृते कर्तव्यं तर्हि प्रकारान्तरेणैव अत्र विग्रहोऽपि दर्शनीयः। नाम अस्माभिः पूर्वं खरणसः इति उदाहरणस्य साधनाय यः विग्रहः प्रदर्शितः खरनासिका इव नासिका यस्य सः खरनसः इति, तत्र च सप्तम्युपमान इत्यादि वार्तिकेन तत्र समासश्च यः विहितः अस्माभिः सप्तम्युपमान पूर्वपदस्य उत्तरपदलोपश्च इत्यनेन उत्तरपदलोपश्च यथा कृतः नासिका इत्यस्य तद्वदेव अत्रापि संगतिः कर्तुं शक्यते। खरणसः इत्यपि उदाहरणं तत्र अच प्रत्ययान्तं सम्भवति इति अग्रे वक्ष्यति, स्वयमेव वक्ष्यति। यत्र समासान्तः अच प्रत्ययः न भवति वार्तिकेन तत्र खरणाः इति भवति, तत्र सत्यं खरणाः इति प्रयोगः। यत्र समासान्तः अच इति प्रत्ययः भवति तत्र तु खरणसः इति प्रयोगः अस्माभिः पूर्वं पठितः एव। अतः प्रकृते नस् विधानं यद् कृतं वर्तते विकल्पेन तत्र विकल्पेन नाम एकस्मिन् पक्षे केवलः नस् इति आदेशः एव भविष्यति, अपरस्मिन् पक्षे अच इति समासान्तः अस्मिन् पक्षे नस् इति एकः आदेशः केवलः एव भवति, समासान्तः अच इति प्रत्ययः न भवति। समीचीनं। खुरणाः खरणाः इति उदाहरणं लभ्यते, इत्यादीनि उदाहरणानि लभ्यन्ते। पक्षे तु समासान्तः अच अपि अस्ति, तद् वक्ष्यति, अग्रे एव वक्ष्यति। प्रकृते व्याख्यात्रा यद् विग्रहः कृतः सः तु चिन्त्यः कः खररूपा नासिका, कुतः रूपा इत्यस्य तेन लोपः कथं क्रियमाणः वर्तते इति, अथवा खरनासिका इव नासिका यस्य इत्यस्य एव तत्र अर्थपरतया विग्रहं प्रदर्शयन्नस्ति वा इति वा तत्र द्रष्टव्यम् भवतु। यतः रूपा इत्यस्य उत्तरपदलोपविधानं तु उत्तरपदलोपानि अस्माभिः तु द्वित्रेषु स्थलेषु एव पठितानि वर्तन्ते। तदेव सप्तम्युपमान इत्यादि वार्तिकेन, पुनः नयोस्त्यर्थानां वाच्यो वाचोत्तरपदलोपः इत्यनेन, अपि च प्रादिभ्यः धातुजस्य वाच्यो वाचोत्तरपदलोपः इत्यनेन वार्तिकेन वा। ततः तद्भिन्नम् उत्तरपदलोप व्यवस्थापनं तु एतावत्पर्यन्तं वयं न दृष्टवन्तः स्मः। भवतु। अग्रे कथयति पक्षे खुरनासिकः इति खरनासिकः इति च भवति इत्यत आह इति। नाम पक्षे तत्र खुरनासिकः खरनासिकः इत्यपि प्रयोगः अपेक्षितः। अतः किं कथयति अजपीष्यते इति, नाम पक्षे अच इति समासान्तः प्रत्ययः अपि भवति इत्यर्थः। तर्हि किं कथयति अच प्रत्यय सहितः नसादेशः इत्यर्थः। तर्हि अच प्रत्यय सहितः नसादेशः यदि, तर्हि खुरनासिकः खरनासिकः इति प्रयोगः कथम्? व्याख्यातुः पूर्वं या पंक्तिः व्याख्यात्रा उच्यमाना वर्तते तस्यां पंक्तौ तत्र किम् उक्तवान्? पक्षे खुरनासिकः इति खरनासिकः इति च न भवति इत्याह। नाम पक्षे खुरनासिकः खरनासिकः इति न भवति, पक्षे
तदेव खुरणसः खरणसः इत्येव भवति इत्यर्थः। यथा खरणसः इति अस्माभिः पूर्वं पठितं। नाम प्रकृतवार्तिकेन विकल्पः यः आरब्धः तस्य विकल्पस्य अन्यस्मिन् पक्षे तत्र नासिका शब्दस्य स्थाने नसिति आदेशस्तु भवत्येव, समासान्तः अच् इति प्रत्ययोऽपि भवति इत्यर्थः। तदेव कथयति अग्रे किम् अच् प्रत्ययसहितः नसादेशः इत्यर्थः। अतः खरणसः इति उदाहरणं लभ्यते। परन्तु एतत् सर्वं विकल्पप्रपञ्चः यः वर्तते, एषः विकल्पप्रपञ्चः दीक्षितस्य स्वकीयः वर्तते। तत्र तेन न ज्ञायते खुरणसः इत्यादयः प्रयोगाः दृष्टाः स्युः कदाचित्। दृष्टाश्चेत् उद्धरणीयाः खलु, दातव्याः प्रकृते। परन्तु भाष्ये विकल्पस्तु न सूतरान् दृश्यते। भाष्ये तु खुरखराभ्यां वा नस् इति न श्रूयते, खुरखराभ्यां नस् इत्येव श्रूयते भाष्ये। अतः भाष्ये यदि तथा नाम विकल्पेन खुरखराभ्यां तत्र नस् इति उच्यमानः वर्तते, अपि च तद् वार्तिक आरम्भसामर्थ्यात् तत्र समासान्तः अच् न भवति इति च तत्र विधानं यदि एतेन वार्तिकेन दृश्यमानं वर्तते, तर्हि तु खरणसः इति प्रयोगः एव न स्यात् वस्तुतः। खरणसः इति प्रयोगस्य सर्वथा उत्पत्तिरेव न स्यात्। तर्हि प्रयोगः खरणाः इत्येव प्रयोगः स्यात्। अतः एव तत्र काशिकाकारेण अतीव तत्र उदाहरणेषु विचिन्त्य उदाहरणानि दत्तानि सन्ति। तत्र काशिकायां वर्तन्ते द्रुरिव नासिका अस्य द्रोणसः इत्येव, अपि च वाध्रीणसः इति उदाहरणद्वयं प्रदत्तं वर्तते। प्रत्युदाहरणे सह गोनसः इति उदाहरणं स्वीकृतवान्। प्रकृते तु ऋगयनमिति आदाय अस्माभिः विचारः कृतः। पूर्वोदात्त संज्ञायाम् अगः इत्यस्य प्रत्युदाहरणेन णत्वसन्दर्भे। ऐनासिकायाः इत्यस्य प्रत्युदाहरणाय तु तुङ्गनासिकः इति प्रत्युदाहरणं स्वीकृतवान्। संज्ञायां किमिति तुङ्गनासिकः तुङ्गनासिकः इति कस्यचित् संज्ञा नास्ति इति कृत्वा प्रकृते समासान्तोऽपि न भवति, नसादेशोऽपि न भवति इति। कुतः संज्ञा गम्यमाना नास्ति इति। अस्थूलादिति किं तत्र स्थूलनासिको वराहः तत्रापि संज्ञा नास्ति इति कृत्वा तत्र नसादेशः न भवति, समासान्तोऽपि न भवति इति। ततः तेन वार्तिकम् उक्तं, भाष्ये यथा उक्तं वर्तते किं खुरखराभ्यां न स्वक्तव्यः इति। तस्य उदाहरणद्वयं दत्तं किं खुरणाः खरणाः इति। तर्हि वार्तिकद्वारा खरणाः इति एकमेव उदाहरणं इत्येव उदाहरणं सम्भवति। दीक्षितेन यत् पूर्वं व्याख्यातं, पूर्वं यद् उदाहृतं वर्तते खरणसः इति, तत्तु उदाहरणं न सम्भवति इति भाष्यम् ओवर्टेक् कृत्वा भट्टोजिदीक्षितः अत्र प्रवृत्तिं कृतवान् अस्ति। तस्य एषा प्रवृत्तिः यथा अत्र व्याख्याता उच्यमाना वर्तते, वस्तुतः व्याख्याता कुतः उच्यमाना वर्तते, शेखराद् उच्यमाना वर्तते तस्य एषा अप्रवृत्तिः, तस्य एषा प्रवृत्तिः नाम भाष्योल्लङ्घन प्रवृत्तिः इति। भाष्ये अयं प्रयोगः न दृश्यते। यदि प्रयोगः क्वचित् भाष्ये एषा व्यवस्था न दृश्यते, का खरणसः इति प्रयोगः न सिद्ध्यति एव। कुतः तत्र खुरखराभ्यां केवलः नस्येव भवति, अच् इति न भवति। अच् इति समासान्ते सति तत्र खरणसः इति प्रयोगः सिद्ध्येत, परन्तु अच् इति समासान्तवारणाय एव खलु तत्र खुरखराभ्यां न वक्तव्यः इत्यस्य वार्तिकस्य आरम्भः क्रियते। यदि प्रकृते अजपि स्यात्, नाम खुरखराभ्याम् इत्यनेन अजपि स्यात्, तर्हि तु ऐनासिकायाः इत्यनेनैव सिद्धे वार्तिकस्य किं प्रयोजनम्? अपि च तत्र खुरखराभ्यां नस् इति ऐनासिकायाः इत्यनेनैव सिद्ध्यति इत्येतत् तत्र प्रयोजनं तु अनुपदम् उक्तमेव अस्माभिः, नाम व्याख्यात्रादिभिः अपि च ग्रन्थकारेण, नाम तत्र अच् इति न भवति इति। परन्तु विकल्पारम्भः यः कृतः वर्तते, विकल्पकल्पना या कृता वर्तते, सा कल्पना तु दीक्षितस्य एव अस्ति। भाष्ये स्थिता सा कल्पना नास्ति। अतः खुरणसः इति भाष्यसम्मतः प्रयोगः नास्ति। अस्तु, दीक्षितेन यदि खुरणसः इति प्रयोगः दृष्टश्चेदपि तेन उद्धरणं दातव्यं। शिष्टप्रयोगः तत्र कश्चन पुरस्तात् आनीय स्थापनीयः। यदि
तादृशः शिष्टप्रयोगः न लभ्यते तर्हि भाष्योल्लङ्घनम् आदाय अग्रे न गन्तव्यम्। अथवा मुनित्रय असम्मतत्वात् तस्य प्रयोगस्य तत्र असङ्गतिः वा अथवा अतीव शिष्टप्रयोगः कश्चन लक्षितः तर्हि प्रकारान्तरेण बहवः प्रकाराः तत्र वर्तन्ते शिष्टानां प्रयोगाणां संरक्षणाय। कृशोदरादीनि यथोपदिष्टम् इति गणः वर्तते, तत्र तादृशाः एव प्रयोगाः उपन्यस्यन्ते, स्थाप्यन्ते, ये प्रयोगाः सूत्रादिमाध्यमेन न सिद्ध्यन्ति। अतः भाष्यस्य उल्लङ्घनं कृत्वा या प्रवृत्तिः अत्र दर्शिता दीक्षितेन सा तु प्रवृत्तिः तदेव चिन्त्या एव नाम भाष्ये न दृश्यते इति कृत्वा अस्माभिः वस्तुतः सा प्रवृत्तिः न स्वीकार्या इति। अतः तथापि एकवारं प्रौढमनोरमायां किं कथयति तत्तु एकवारं तत्र गत्वापि द्रष्टुं शक्नुमः। परन्तु शेखरकारः प्रौढमनोरमादिकम् आलोड्य एव कथयति। अतः शेखरकारेण नागेशेन तत्र भाष्ये इदं न दृश्यते इत्युक्त्वा दीक्षितस्य अतिरिक्तः कश्चन भाष्योल्लङ्घितः प्रयत्नः अत्र ध्वनितः वर्तते। अतः एतादृशस्थलानि अपि अवश्यं बुद्धौ स्थापनीयानि अस्माभिः। सर्वात्मना दीक्षितवचनं सर्वं वेदवचनम् इति मत्वा तत्र विचिन्त्य एव बुद्धिः कर्तव्या। यद्यपि विद्वान् अपि च सूक्ष्मेक्षिकया ग्रन्थस्य निर्माणं कृतवान् वर्तते, परन्तु एतादृशभाष्यविरोधः यत्र वर्तते सः भाष्यविरोधः अथवा भाष्योल्लङ्घनं यत्र यत्र वर्तते तत्तु अस्माभिः सूत्रां न स्वीकर्तव्यम्। अतः खरणसः इति प्रयोगः न इत्येव, खरणाः इत्येव प्रयोगः इत्यर्थः भवतु। तर्हि एतावत्पर्यन्तम् अस्माभिः एतत् सूत्रगतविचारद्वयं प्रकृते उपस्थापितं वर्तते। नाम एतत् सूत्रविचारः कृतः, एतत् सूत्रद्वयविचारः अत्र कृतः, ऐनासिकायाः इत्यादि पूर्वपदादित्यादि च। अतः वार्तिकं च तत्र पठितम्। अतः एतत् मनसि कृत्य भवन्तः प्रवर्तनां कुर्वन्तु। अग्रिमपाठे अग्रिमं सूत्रमादाय उपस्थिताः भवामः। तावत्पर्यन्तं भवतु शुभदिनं। मङ्गलं मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्त कौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः।